त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव वन्दनाम् मृत्युर्मुक्षीयमामृतात् ॐ जुषः त्र्यम्बकमियजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारूपमिव वन्दनान् मृत्युर्मुक्षीयमामृतात् ॐ युंशां त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारूपमिव वन्दनान् मृत्युर्मुक्षीयमामृतात् ॐ युंश्वः ॐ त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्